एतावदेव अस्मिन् विषये अहम् इदानीं तावदेव उक्त्वा वयमेवं कुर्मः। इदानीं एतावत् एतत् किञ्चित् विवरणं कृत्वा इदानीं वयम् अग्रिमकार्यक्रमं प्रति गच्छामः। सामान्यतः भवन्तः ज्ञातवन्तः अत्र द्विधा अहं व्याख्यानं कृतवान्। अत्र यः व्याकरणपक्षे तु वैकृतं समधिक्रान्तः अर्थात् वैकृत प्राकृत इत्यादि अवस्थाम् अतीत्य वस्तुतः शब्दो नाम किम् अथवा स्फोटात्मा स्फोटरूपे दर्शनार्थे तु मायाजनित एतत् प्रपंच एतत् सर्वं प्रपंचं वा प्रपंचे क्रियाः कालदेशादि भेदान् समुपक्रान्ताः आलोकतमसी व्यतीत्य किं प्राप्नोदियं प्रकाशं समुपासते इति एकः अर्थः। तत् प्राप्ति निमित्तं तत् ज्ञान प्राप्ति निमित्तं व्याकरणम् आवश्यकम् इति एकः विषयः। तावदुक्त्वा वयम् एकवारं पठित्वा अग्रे गच्छामः। प्रकाशं यमुपासते अग्रे गच्छामः। यत्रवाचो निमित्तानि शब्दपूर्वेण योगेन आसन्ते प्रतिबिम्बवत् शब्दपूर्वेण योगेन हसन्ते प्रतिबिम्बवत् भवतां गृहेषु बहु कार्याणि चलन्ति इव मम भासते ध्वनिना। मम प्राकृतध्वनि वैकृतध्वनि सर्वं भवति अत्र। अस्तु, यत्र वाचः निमित्तानि चिह्नानि इव अक्षरस्मृतेः शब्दपूर्वेण योगेन भासन्ते प्रतिबिम्बवत् इति पदच्छेदः। यत्र वाचः निमित्तानि चिह्नानि इव अक्षरस्मृतेः शब्दपूर्वेण योगेन भासन्ते प्रतिबिम्बवत्। तत्र एकः विषयः अस्ति, एवमस्ति एकः प्रश्नः। तत्र भवन्तः वदन्ति स्फोटरूपस्य शब्दब्रह्मणः एकत्वम् अस्ति इति भवन्तः वदन्ति। शब्दब्रह्मणः स्फोटरूपस्य शब्दब्रह्मणः स्वरूपं नाम स्फोटस्वरूपम् अस्ति इति वयम् उक्तवन्तः। स्फोटरूपस्य शब्दब्रह्मणः एकत्वम् अस्ति इति भवन्तः
कथं वक्तुं शक्नुवन्ति इति पूर्वपक्षः तत् मनसि निधाय कारणं किमस्ति कथं वक्तुं शक्नुवन्ति इत्यस्य प्रश्नस्य आधारः कः अस्ति इत्युक्ते यदा भिन्न भिन्न प्रकार वस्तूनि लोके सन्ति नाना नानात्वम् अस्ति सर्वत्र यदा तत्र पश्यतु तत्र ननु यत् युगपत् एकस्मिन्नेव काले विरुद्ध संसर्गवत् तन्नाना अर्थात् परस्पर विरुद्ध वस्तु द्विशैभ द्विशभ एकशभवान् गव अश्वादिः अर्थात् तत्र द्विशभः भवति गावः एकशभवान् अश्वादि शभः इति तस्य पुरः यदा पादे पादाग्रेयः भागः भवति शभः इत्युच्यते तर्हि द्विशभः एकशभवान् गव अश्वादि युगपत् एवं कत्वा गत्वादि धर्मवान् स्फोटः तस्मात् नाना इति कथं स्फोटरूपस्य शब्दब्रह्मणः एकत्वमद ककारः ककार गकारादिभेदेन भवन्ति वर्णाः लोके भी भिन्न भिन्न पदार्थाः भवन्ति परस्पर विरुद्धाः पदार्थाः भवन्ति एकस्य धर्मः अपरस्मिन् नास्ति अपरस्य धर्मः अपरस्मिन् गोः धर्मः गोत्वं गोत्वमिति धर्मः अश्वे नास्ति अश्वत्वमिति धर्मः गवि नास्ति कत्वं गत्वे नास्ति गत्वं कत्वे नास्ति तर्हि सर्वं परस्पर विरुद्धमस्ति यदा वयं किं कथं पश्यामः वयं कमपि कृत्वा वदामः वा यदा एतदपि ब्रह्म अस्ति तदपि ब्रह्म अस्ति तर्हि मम एकः बकरी अस्ति तत् स्वीकरोतु भवतः गावं ददातु गौ धेनुं मह्यं ददातु इति वक्तुं शक्यते वा तन्न शक्यते कारणम् अजः अजः भवति गावः गावः भवति गौ गौ भवति तर्हि परस्परविरुद्धमेव अस्ति तर्हि भवन्तः कथं वक्तुं शक्नुवन्ति यत् सर्वम् एकमस्ति इति एकत्वं कथं वक्तुं शक्नुमः इति कारणम् एतत् सर्वं परस्परविरुद्धमस्ति तर्हि परस्परविरुद्धस्य कथं भवन्तः एकत्वं कर्तुं शक्नुवन्ति स्फोटरूपस्य तस्मात् कथं स्फोटरूपस्य शब्दब्रह्मणः एकत्वम् इति अवतारिका अर्थात् विश्वे सर्वप्रकारकपदार्थाः परस्परविरुद्धाः दृश्यन्ते तत्सर्वम् अनन्तरं भवति भवतः एतस्य सर्वेषामपि एकत्वमस्ति आधारः एकः इति स्फोटरूपस्य शब्दब्रह्मणः एकत्वमपि प्रतिपादयति एतत् कुत्रचित् सम्यक् नास्ति इति तत्र कुत्रचित् किं वदामः तत्र कश्चन मतभेदः पूर्वपक्षः तर्हि तत्र तत्र आचार्यः तस्मिन् विषये किञ्चित् प्रतिपादयितुं प्रयत्नं करोति तस्य विवरणम् एवमस्ति तद् वयं किञ्चित् सामान्यविवरणं कृत्वा अग्रे गच्छामः यत्र वाचः अक्षरस्मृतेः चिह्नानि तत्र किमस्ति यत्र स्फोटाख्ये शब्दब्रह्मणि इत्यर्थः तत्र किं भवति यत्र यत्र वाचः वाचः अक्षरस्मृतेः इति अक्षरस्मृतेः इव अक्षरस्मृतेः चिह्नानि इव अक्षरस्मृतेः चिह्नानि इव अक्षराणां चिह्नानि यदा वयम् अपूर्वमुक्तवान् कथं यदा अक्षराणां कथं भवति इति अहं पूर्वम् उक्तवान् भवन्तं यदा वयं कथं लिखामः तर्हि अक्षराणां कृते वयं चिह्नानि कुर्मः खलु अक्षराणां कृते वयं चिह्नानि कुर्मः तत्त्वमपि नास्ति गगात्वमपि नास्ति अत्र केवलम् अस्माभिः आरोपिततद्भावः एक अकारः इति देवनागरी लिप्यां भवन्तः लिखन्ति अकारः देवनागरी लिप्यां लिखित्वा भवन्तः वदन्ति एषः अकारः इति वस्तुतः सः अकारः वा नास्ति सः किमस्ति वस्तुतः वाचः किं भवति अक्षरस्मृतेः चिह्नानि भवन्ति केवलं निमित्तानि भवन्ति तद् केवलम् अवगमनाय निमित्तानि भवन्ति तदेव यत्र शब्दब्रह्मणि स्फोटाख्ये शब्दब्रह्मणि यदा किं भवति अक्षरस्मृतेः चिह्नानि इव अक्षरस्मृतेः इत्युक्ते अक्षराणां स्मृतिचिह्नम्
अक्षराणां स्मृतिचिह्नानि इव। स्मृतिचिह्नं नाम किमस्ति? स्मरणार्थं वयं लिखित्वा स्थापयामः, तत् स्मृतिचिह्नम्। अक्षराणां लिपीनां किं कार्यमस्ति? लिपीनां किं कारणं, किं किं किम् उपकारः, कः उपकारः? लिपीनाम् एक एव उपकारः। कः उपकारः? अक्षरस्मृति। अक्षरस्मृति इति उच्यते तद् अक्षरस्य स्मृति। अर्थात् यत्किमपि वयं वदामः तत्सर्वम् अस्माकं स्मरणे न तिष्ठति इति कृत्वा वयं किं कुर्मः? तत्र चिह्नरूपेण तत् स्थापयामः, अर्थात् लिपिरूपेण। यदा तत्र यत्र स्फोटाख्ये शब्दब्रह्मणि किम् अस्ति? अक्षरस्मृतेः चिह्नानि इव, अर्थात् बोधनिमित्तानि भवन्ति। चिह्नानि किं भवति? बोधनिमित्तानि भवन्ति। अग्रे गत्वा स्मरणार्थं बोधार्थं निमित्तानि भवन्ति, अर्थात् केवलं निमित्तमस्ति तद् अक्षरस्मृति इति। एवम् अर्थात् स्मृति इति केवलम् अर्थ यत्र यत्र वाचः अक्षरस्मृतेः यत् इव यत्र यत्र अक्षरस्मृतेः चिह्नानि बोधनिमित्तानि सः अक्षरस्मृतेः चिह्नानि निमित्तानि भवन्ति। तद्वद् शब्दपूर्वेण योगेन, शब्दपूर्वेण योगेन किं भवति? प्रतिबिम्बवद् भासन्ते इति। किं? शब्दपूर्वेण योगेन, शब्दपूर्वेण योगेन इत्युक्ते साधु शब्दज्ञानप्रयोगपूर्वकेण योगेन तत् किं प्राप्नोति? प्रतिबिम्बवत् भासन्ते इत्यर्थः। प्रतिबिम्बवत् भासन्ते इति अर्थात् मूलशब्दः अथवा मूलशब्दब्रह्म इति वयं यदुच्यते तद् अथवा शब्दब्रह्मणि किं भवति? अक्षरस्मृतेः चिह्नानि इव, अक्षरस्मृतेः चिह्नानि इव तत्र किं भवति? यदा यदा तत्र यदा तद्वद् किं भवति? यदा शब्दस्य व्यक्तताये वागभिव्यक्तिनिमित्तं, वाचः अभिव्यक्तिनिमित्तं किं भवति? ध्वनिगताः कत्वादिजातयः शब्दाभिव्यक्तिपूर्व भाविध्वनिना इति सर्वं तत्र दत्तमस्ति, भवन्तः एकवारं द्रष्टुं शक्नुवन्ति। पश्यतु यत्र स्फोटाख्ये शब्दब्रह्मणि किं भवति? अक्षरस्मृतेः चिह्नानि इव, लिपयः इव, वाचः इत्युक्ते वाग् अभिव्यञ्जकस्य प्राकृतध्वनेः निमित्तानि, वाग् अभिव्यक्तिनिमित्तध्वनिगताः कत्वादिजातयः, अर्थात् एते सर्वे कत्वं वा गत्वं वा किमपि वा भवतु यत्किमपि जाति तत्सर्वं वस्तुतः किं भवति? शब्दपूर्वेण योगेन, शब्दपूर्वेण योगेन इत्युक्ते शब्द अभिव्यक्ति पूर्वभावि ध्वनिना, अर्थात् शब्द अभिव्यक्ति केन भवति? शब्दाभिव्यक्ति ध्वनिना भवति, तर्हि शब्दाभिव्यक्ति पूर्व भावि ध्वनिना, अर्थात् प्रथमं ध्वनि तदनन्तरं शब्दस्य अभिव्यक्ति भवति। यः कोऽपि वा किमपि वदति प्रथमं किं शृणुमः? वयं ध्वनिं शृणुमः, ध्वनिं श्रुत्वा शब्दस्य अभिव्यक्ति भवति। यदा अक्षरं चिह्नं पठित्वा अक्षरस्य स्मरणं वयं कुर्मः तद्वद् ध्वनिं श्रुत्वा शब्दस्य अवगमनं भवति इति शब्दाभिव्यक्तिपूर्वभावि ध्वनिना योगेन सम्बन्धेन भेद अग्रहणम् इति अशब्दपूर्वेण योगेन। तत्र किं भवति? एतत् सर्वं प्रतिबिम्बे इव भासन्ते, अर्थात् एतत् सर्वं प्रतिबिम्ब इव अस्ति, प्रतिबिम्ब इव भासन्ते, अर्थात् शब्दः शब्दः इति अथवा नित्यं यदस्ति तस्य वस्तुतः प्रतिबिम्बमिव भासते सर्वत्र। यदा वयम् एकम् उदाहरणं तत्र पश्यामः, यदा चन्द्रः अस्ति, चन्द्रस्य प्रतिबिम्बः भवति, चन्द्रस्य प्रतिबिम्बः भिन्नभिन्नस्थानेषु भवति, भिन्नभिन्नस्थानेषु भवति, भिन्नभिन्नस्थानेषु भवति इति कृत्वा चन्द्रः भिन्नभिन्नाः भवन्ति वा? न भवन्ति। सूर्यः एकः अस्ति, सूर्यस्य प्रतिबिम्बः तु सर्वत्र दृश्यन्ते, तत्तु जलेऽपि दृश्यते, दर्पणेऽपि दृश्यते, खड्गेऽपि दृश्यते,
भिन्न भिन्न स्थानेषु दृश्यन्ते, परन्तु इत्युक्ते इत्युक्ते सूर्यः अनेके सूर्याः सन्ति वा? न सन्ति, एक एव सूर्यः अस्ति। तद्वत् अत्र एक एव शब्दः, एक एव शब्दः, तत्र किं भवति? शब्दपूर्वेण योगेन तत्र किं भवति? तत्र ध्वनिना सह भिन्नं प्रतिबिम्बवत् प्रतिबिम्बवत् भासते इति तस्य आशयः। तर्हि तत्र किं भवति? शब्दपूर्वेण योगेन इत्युक्ते एतस्य आशयः एवम् अस्ति, शब्दः व्यवहारनिमित्तैः वर्णपदवाक्यैः भिन्नमिव प्रतीतिः भवति, वस्तुतः सा प्रतीति प्रतिबिम्बदर्शनम् अस्ति, वस्तुतः भेदः नास्ति, प्रतिबिम्बम् इव अस्ति, प्रतिबिम्बस्य सत्त्वं नास्ति, प्रतिबिम्बः इति कदापि सत्यं नास्ति, प्रतिबिम्बः इति भ्रमः, तद् वस्तुतः सत्यं नास्ति। तेन कारणेन सूर्यः, सूर्यस्य दश प्रतिबिम्बानि, तर्हि सूर्यः सत्यं, प्रतिबिम्बानि मिथ्या, तत् सत्यं नास्ति। तर्हि एवमेव घटपटादयः यत्किमपि अत्र दृश्यन्ते तत्सर्वं वस्तुतः एकस्य अद्वितीयस्य शब्दब्रह्मणः प्रतिबिम्बवत् भवन्ति इति तस्य आशयः। तर्हि प्रतिबिम्बवः, प्रतिबिम्बं तु यत्र प्रतिबिम्बते तस्य आधारेण भवति, तस्य आधारेण भवति। यदा यदा भवतः मुखमेकमस्ति, भवन्तः एकदर्पणं सामान्यदर्पणे भवतः मुखम् एकविधं दृश्यते, यदि दर्पणस्य किञ्चित् परिवर्तनं भवति, तस्य लेन्स् परिवर्तनं भवति, मुखं किञ्चित् वक्रीकृत्य दृश्यते। भवन्तः एकं पात्रं स्वीकृत्य तत्र मुखं पश्यति, तत्र किञ्चित् भिन्नं दृश्यते। तदनन्तरं भवन्तः अन्यत्र गत्वा किमपि अन्यत्र पश्यति, तद्भिन्नं। तर्हि वस्तुतः भवतः मुखे भेदः अस्ति वा एतादृश? नास्ति, मुखं तु एकमेव अस्ति, तदेव अस्ति, परन्तु तत्र तत्र भिन्नरूपेण यद् दृश्यते तत्सर्वं वस्तुतः किमस्ति? प्रतिबिम्बम् अस्ति। तद्वत् अत्रापि शब्दः तु एक एव अस्ति, तद् भिन्नभिन्नपदार्थेषु भिन्नभिन्नरूपेण तत्र कथं भवति? प्रतिबिम्बवत् तद् भवति इत्यर्थः। तदा तदेव वस्तुतः शब्दतत्त्वं सत्यम्, अन्यसर्वं तत्र मिथ्या इत्यर्थः। अनन्तरं तादृश ज्ञानपूर्वकप्रयोगे, वस्तुतः साधु ज्ञानप्रयोगपूर्वकयोगेन किं भवति? तत्र प्रतिबिम्बवत् भासते इति भवति। अनन्तरम् एतत् ज्ञानं, वस्तुतः अत्रापि किं भवति? एतत् ज्ञानं व्याकरणेन लभ्यते इत्यर्थः। अर्थात् एतत् शब्दब्रह्म तदेकम्, अन्यत् सर्वं घटपटादिरूपेण दृश्यते, यत्किमपि अस्ति तत्सर्वं प्रतिबिम्बवदस्ति इति यत् ज्ञानं भवति, तत् ज्ञानं कुतः प्राप्नोति? व्याकरणज्ञानेन प्राप्नोति इति एतस्य कारिकायाः आशयः। तत्र पुनरपि एकवारम् अहम् अन्वयं वदामि, यत्र वाचः अक्षरस्मृतेः चिह्नानि बोधनिमित्तानि भवन्ति। वाचः इति तत्र वाचः इति षष्टि, अर्थात् वाक् इत्यस्य शब्दस्य इत्यर्थः। यत्र शब्दस्य अक्षरस्मृतेः चिह्नानि बोधनिमित्तानि भवन्ति, तद्वत् शब्दपूर्वेण योगेन, शब्दपूर्वेण इत्युक्ते साधु शब्दज्ञानप्रयोगपूर्वकेण योगेन क्रमसंहाररूपेण इति, अर्थात् तत्र एकः क्रमः भवति, क्रमसंहाररूपेण किं भवति? प्रतिबिम्बवत् भासते, बिम्बात् यदा प्रतिबिम्बं भवति तद्वत् भासते, भासन्ते इत्यर्थः। तत्र एतद् भासन्ते इति अवगन्तुम्, अर्थात् एतद् वस्तुतः प्रतिबिम्बितमस्ति इति अवगन्तुं तत्र किम् आवश्यकम्? व्याकरणज्ञानम् आवश्यकम्। व्याकरणज्ञानेन विना एतद् अवगन्तुं वयं न शक्नुमः इति व्याकरण अध्ययनस्य अपरम् एकं प्रयोजनम् इति तावदुक्त्वा एषा कारिका अत्र समाप्ता भवति। पठामि एकवारम्। यत्र वाचो निमित्तानि, यत्र वाचो निमित्तानि चिह्नानि वाक्षरस्मृतेः, चिह्नानि वाक्षरस्मृतेः
शब्दपूर्वेण योगेन भासन्ते प्रतिबिम्भवत् भवन्तः किमपि प्रष्टुम् इच्छन्ति प्रष्टुं शक्नोति कारिकाद्वये यत्किमपि भवन्तः प्रष्टुम् इच्छन्ति प्रष्टुं शक्नुवन्ति अन्यथा वयम् अत्र इदानीं समापयामः अद्य अस्माकम् इदानीं कुत्र आगतवन्तः वयं विंशति भवतां संशयाः सन्ति तर्हि भवन्तः तद् अस्माकं वाट्सप् गणः अस्ति तत्रापि भवन्तः प्रष्टुं शक्नुवन्ति चिन्ता नास्ति मम समयानुसारम् अहम् उत्तरं ददामि परन्तु भवती तद् रेकार्डिङ्ग् इदानीं कदाचित्